गरुडावतारं संसारसारं भुजगेन्द्रहारं शलावसन्तं हृदयारविन्दे भवं भवामि सततनमामि त्वमेव माता पिता त्वमेव त्वमेव बन्धो दुष्टा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव जलेन शीतलीकरण पुष्पदेवताभिवन्दनं परमात्मादेवताभिवन्दनं आराधिग्रहणम् आत्मादेवताभिवन्दनं आराधिग्रहणं भस्मप्रक्षाल्य मन्त्रपुष्पाञ्जलि ओम जगदेन जगमय जन्मदेव सानि धर्माणि प्रथमान्य सखनाते हनागः महिमानः सजचन्द्रशतपूर्वे राध्याः शान्तिदेवाः नानासुगन्धपुष्पाणि हाकारो भवानि च पुष्पाञ्जलिर्मया दत्तां गृहाणां परमेश्वरी मन्त्रपुष्पाञ्जलिं समर्पयामि तदख्या ओम जय तीर्थानि प्रजनन्ति शिखातानि संज्ञया रेखा कुंसा त्रयोदशेव धर्माणि तत्मदे नमः सर्वैता